च कवचिने च नमः शूलाय च शूलसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुष्णवे च प्रमृताय च नमो दूताय च प्रहिताय च नमो निषङ्गे च नमस्तीक्ष्णे च वेदायुधे च नमः स्वायुधाय च तन्मने च नमः स्तुत्याय च पद्याय च नमः काट्याय च नीत्याय च नमः सूत्याय च नत्याय च नमो नाट्याय च वैसन्ताय च नमः कूप्याय च वर्ष्याय च नमो वर्ष्याय च वर्ष्याय च नमो वेद्याय च विद्युत्याय च नमः इन्द्रियाय च नमो आद्याय च रेष्म्याय च नमो वासव्याय च वासुवाय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शब्दाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च दूरे वदाय च नमो अन्द्रे च अनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च वयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः कीर्त्याय च मूल्याय च नमः भाग्याय च भाग्याय नमः प्रधनाय उत्तरणाय च महादार्याय च लाभ्याय च नमः शाक्याय च वेण्याय च नमः शिखत्याय च प्रभाष्याय च नमः हिरण्याय च प्रभत्याय च नमः किकुम्भिलाय च क्षयनाय च नमः कवर्तिने च वर्धये च नमो गोष्ठ्याय च कृत्याय च नमः स्तल्प्याय च वेद्याय च नमः काह्याय च परेष्ठाय च नमो कृतज्ञाय च निवेद्याय च नमः पागुंसव्याय च रगस्याय च नमः शुष्क्याय च हरिद्याय च नमो लोक्याय च लोक्याय च नमो ऊर्याय च शून्याय च नमः पन्याय च वर्णलत्याय च नमो भगवानाय च विद्यते च नमः कीर्तये च प्रकीर्तये च नमो वैकेभ्यो देवानां हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वकेभ्यो नमः आनिर्हतेभ्यो नमः आनिर्हतेभ्यो लाभे अन्धसस्पदे दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनां भावेर्मारोपो येषां किञ्चनामपद यावे रुद्रशिवादो शिवा विश्वाकवेषगी शिवा रुद्रस्य वेषगी तया नो मृडजीवसे रुद्राय तपसे पद्ये क्षयद्वीराय प्रवरामहे मते चतुष्पदे संग्रामे अस्मिन्ननादुरो वयस्कृति क्षयद्वीराय नमसामिते मते यच्छन्त्योश्चमरुरायुधे श्यामतवरुद्रप्रणीतो मानो महान्तमुदमानो अल्पकं मानो उक्षन्तमुदमानो उक्षितो मानो वदे पितरं मोदमातरं प्रियामानस्तनुवो रुद्रवीर्षः मानस्तोके अनये मान आयुषिमानो घोषमानो अश्वेषु वीर्षः वीरान् मानो रुद्रवामिदोपदीरं नमसाभिधेमहे आराध्ये गोब्धबुधपूर्षज्ञे क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षाजनो अजितदेव प्रोक्यदाशनश्चर्मये च विवर्धाः सुरङ्गत्तचलय्यानं मृगन्नवीमोहकुनुग्रहम् राजते रुद्रस्तवानो अन्यन्ते अस्मन्निवमन्दुसेनाः परिणो रुद्रस्य हेतुर्वृणक्तु परित्रेतस्य दुर्मतिरायोः आस्थिरामहवज्ञस्तमीश्वस्तोकायतनयाय मृळय मीयुद्धमः शिवतमः शिवो नः सुमनापः परमे वृक्षायुधं निधाय कृत्तिं वसानाचरमनागमिप्रदायै नमस्ते अस्तु भगवः यास्ते सहस्रं ते दयोन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा बाहुभोस्तव हेतया ईशानो भगवः पराचीनां भान्ति सहस्राणि सहस्रशो ये रुद्राधिमुख्याम् येषागुं सहस्रयोजने वधन्वानि दन्तसि नीलग्रीवाश्यतिकण्ठाः सर्वातः क्षमाचराः नीलग्रीवाश्यतिकण्ठादिवगुं रुद्रा उपश्रुताः ये विग्रेषु तस्मिन् नीलग्रीवायुधोगिताः ये भूतानामधिपतयो दुरिताः